नमो नमः। अद्यतनं व्याख्यानं भवति शब्दस्य प्रामाण्यं तत्स्वरूपं च। तर्हि नैयायिकास्तावत् प्रत्यक्षानुमानोपमान शब्दानां प्रामाण्यं स्वीकुर्वन्ति। तथा च नैयायिकानां विद्यते तावदेषः आग्रहः यत् एतेषां प्रमाणानाम् आवश्यकता भवति। तत्र एकस्य कस्यचन प्रमाणस्य अपसारणं न संभवति, पुनश्च कस्यचन अन्यस्य प्रमाणस्य योजनमपि न संभवति। तथा च शब्दस्य प्रामाण्यम् अवश्यमेव स्वीकर्तव्यम् इति नैयायिकानां पक्षः। अतएव तत्र वैशेषिकास्तावद्ये केवलं प्रत्यक्षानुमानयोः प्रामाण्यं स्वीकुर्वन्ति, तेषां प्रामाण्यमपि नैयायिक तेषां पक्षमपि नैयायिकाः खण्डयन्ति, पुनश्च शब्दोपमानयोः प्रामाण्यं साधयन्ति च। तथा च प्रथमम् एतत् तावत् विचारणीयं किं भवति शब्द प्रमाणस्य स्वरूपम्। शब्दः आप्तोपदेशः शब्दः इति न्यायसूत्रे प्रतिपादितमस्ति। आप्तोपदेशस्य शब्द प्रमाण रूपता इति स्वीकर्तव्यम्। पुनश्च शब्द प्रमाण विषये यद्यपि एवं चर्चा प्रचलति यत् केवलं दर्शनत्रयम् अपहाय प्रायशः सर्वाण्यपि दर्शनानि शब्दस्य प्रामाण्यं स्वीकुर्वन्ति, परन्तु सर्वेषामपि मते शब्दस्य प्रामाण्यम् एकवेदम् एव न भवति। अतएव नैयायिकानां दृष्ट्या शब्दस्य यथा प्रामाण्यं स्वीक्रियते तथा अन्येषां दृष्ट्या अपि शब्दस्य प्रामाण्यं स्वीक्रियते न वा स्वीक्रियते इत्यपि सर्वं विचारार्हं भवति। यथा तावत् चार्वाकाः, बौद्धाः, वैशेषिकाश्च शब्दस्य प्रामाण्यं न स्वीकुर्वन्ति, परन्तु अत्र इदमपि अवगन्तव्यं यस्तावत् चार्वाकः शब्दस्य प्रामाण्यं न स्वीकरोति, यश्च बौद्धः शब्दस्य प्रामाण्यं न स्वीकरोति, किं सः चार्वाकः बौद्धो वा शब्द प्रयोगं न करिष्यति। स्वकीय अभिप्राय वेदनार्थं स्वकीयस्य अभिप्रायस्य अन्यं प्रति बोधनार्थं शब्दस्य प्रयोगः सर्वेषामपि आवश्यकः। तर्हि ये तावत् शब्दस्य प्रामाण्यं न स्वीकुर्वन्ति तेषां नयेपि शब्द प्रयोगः आवश्यकः एव भवति। यदा हि चार्वाकः केनचित् संभाषते तदानीं तेन शब्दस्य प्रयोगः करणीय एव। तथा च ये तावत् शब्दस्य प्रामाण्यं न स्वीकुर्वन्ति ते किञ्चित् अन्यत् प्रतिपादयन्ति। शब्दस्य विषये तेषाम् एषः अभिप्रायः भवति यत् शब्दः वस्तुतः किञ्चित् न बोधयति इति न, परन्तु शब्दः प्रमाणभूतो न भवति। तत्र तावत् नैयायिकाः ये शब्दस्य प्रामाण्यं स्वीकुर्वन्ति तेषां नये आप्तोपदेशस्य प्रामाण्यं भवति। आप्तोपदेश एव शब्दः इति प्रोच्यते। पुनश्च आप्तपदेन किं ग्राह्यं, कः स्वीकर्तव्यः, कोऽयम् आप्तः, किं केवलं ऋष्यादिरेव आप्तः अथवा अन्योपि कश्चन आप्तः भवितुम् अर्हति। तथा च बहुधा श्रूयते आप्तो नाम स स्यात् यः ऋषिः भवेत्। तर्हि एवं न, नैयायिकास्तावदेवं वदन्ति यत् ऋष्यार्य म्लेच्छानां समानोऽयं व्यवहारः। तथा च
यस्मिन् विषये यस्य ज्ञानमस्ति तस्मिन् विषये स एव आप्तः। अर्थात आप्तत्वं तस्य भवति यस्तावत् प्रमाणेन अर्थम उपलभ्य वदति। प्रमाणेन अर्थम उपलभ्य ज्ञात्वा यह वदति स एव आप्तः। अथवा कदाचित् एवमपि प्रोच्यते रागादिवशादपि नान्यथावादी स आप्तः। यस्तावत् रागवशे राग सत्त्वेपि असत्यं न वदति स आप्तः। अस्तु नाम आप्तोपदेशस्य प्रामाण्यं स्वीक्रियते, शब्द प्रमाणता स्वीक्रियते नैयायिकैः। परन्तु तत्र सन्ति तावत् केचन मीमांसकाः। मीमांसकेषु अग्रगण्या भवन्ति प्राभाकराः। प्राभाकराणां यद्यपि नये शब्दस्य प्रामाण्यं स्वीक्रियते, परन्तु तत्र विद्यते काचिन् महती परिस्थितिः, महती समस्या, महद् वैचित्र्यं। किं तद् वैचित्र्यं? तैस्तावत् लौकिकस्य वाक्यस्य शब्द प्रमाणता न स्वीक्रियते, केवलं वैदिकस्यैव वाक्यस्य शब्द प्रमाणता स्वीक्रियते। एतत्तु अद्भुतमिव प्रतिभाति। तत्र दिनकर्यां शब्द प्रमाण शब्दखण्डे एवं प्रोक्तमस्ति, गुरुमते लौकिकः शब्दः अनुवादकः, वैदिक एव प्रमाणम्। तर्हि वैदिक एव प्रमाणं, लौकिकस्तु तेषां मते अनुवादकः भवति। अनुवादको भवति नाम प्रमाणान्तरेण ज्ञातम् अर्थं बोधयति। अर्थात शब्दस्य तन्मते अज्ञातार्थ ज्ञापकत्वं न भवति। स्मरतु तावत् केचन तावत् दार्शनिकाः प्रमाणस्य लक्षणे अज्ञातार्थ ज्ञापकत्वमपि अनधिगत विषयकत्वं वा अज्ञातार्थ ज्ञापकत्वं वा अंतर्भावयन्ति। तथा च तदेव प्रमाणं भवितुमर्हति यत् अज्ञातम् अर्थं ज्ञापयति। यत्तु ज्ञातम् अर्थं ज्ञापयति, अधिगतम् अर्थं गमयति, न तत् प्रमाणम्। तथा च लौकिकं यद्वाक्यं भवति तत् लौकिकं वाक्यम् अज्ञातम् अर्थं न ज्ञापयति इति तत् प्रमाणं न भवितुमर्हति, तस्य अनुवादकता। अतएव अनुवादकत्वात् अनेकेषां वाक्यानां प्रामाण्यं न स्वीक्रियते। अतएव वेदवाक्येष्वपि प्रामाण्यम् अस्ति न वा, तत्रापि कश्चन एतादृशः प्रश्नः समुपस्थाप्यते यत् वेदवाक्यानामपि अनुवादकत्वात् प्रामाण्यं न भवितुमर्हति। तत्र एतादृशः पूर्वपक्षः कश्चन समुपस्थाप्यते। तथा हि तत्र मीमांसकानां दृष्ट्या, प्राभाकराणां दृष्ट्या शब्दस्य तस्यैव प्रामाण्यं भवितुमर्हति यस्तावत् लौकिको न भवति। लौकिकस्य वाक्यस्य तु शब्द प्रमाणे अंतर्भावो न भवितुमर्हति, तस्य कुत्रचित् अन्यत्र अंतर्भावः, कदाचित् अनुमाने अंतर्भावः स्यात्। अतएव तया रीत्या एव कदाचित् तेषां वाक्यानां प्रामाण्यं न स्वीक्रियते लौकिकानां वाक्यानां। बौद्धास्तावत् वाक्यस्य प्रामाण्यमेव न स्वीकुर्वन्ति। तथा च वैशेषिका अपि शब्दस्य प्रामाण्यं न स्वीकुर्वन्ति। नैयायिकास्तु शब्दस्य प्रामाण्यं स्वीकुर्वन्ति, आप्तोपदेशस्य शब्दस्य प्रामाण्यं स्वीकुर्वन्ति। अथ च आप्तोपदेशत्वेनैव वेदस्यापि प्रामाण्यं न्यायेनैव भवति।
तथा च मीमांसकानां नये वेदानाम् अपौरुषेयत्वात् आप्तोपदेशत्वेन वेदानां प्रामाण्यं न भवितुमर्हति। अथवा आप्तोपदेशपदं कथंचित् अन्यया रीत्या व्याख्यायं भवेत्। आप्तश्चासौ उपदेशः इति आप्तोपदेशः, तथा च आप्तस्य उपदेशः इति षष्ठी तत्पुरुष समासं विहाय आप्तश्चासौ उपदेशः इति कर्मधारय समासं स्वीकृत्य कदाचित् आप्तोपदेशपदेन वेदस्य अपौरुषेयत्वेपि प्रामाण्यं स्वीकर्तुं शक्यम्। यथा च सांख्य दार्शनिकाः कदाचित् तथैव स्वीकुर्वन्ति, यतोहि तेषां मते ईश्वरस्य, यद्यपि तत्र केचन सांख्य दार्शनिकाः एवं कथयिष्यन्ति, वदिष्यन्ति यत् सांख्यमते ईश्वरः स्वीक्रियते, परन्तु सांख्यकारिकायाम् अनेकत्र वा ईश्वरस्य तथा स्वीकृतिस्तु नास्त्येव। पुनश्च ईश्वरस्य यदि स्वीकृतिर्भवेदपि तदानीमपि ईश्वर प्रणीतत्वं वेदेषु न स्वीक्रियते सांख्यदार्शनिकैः। तर्हि आप्तश्चासौ उपदेशः इति रीत्या तस्य प्रामाण्यं स्यात्, तयैव रीत्या कदाचित् प्रामाण्यं स्वीकर्तुं शक्यम्। परन्तु यदि एवं रीत्या प्रामाण्यं स्वीक्रियते अपि तदानीमपि किं भविष्यति, का समस्या? लौकिकस्य वाक्यस्य प्रामाण्यं, वैदिकस्य वाक्यस्य च प्रामाण्यं एकयैव पद्धत्या स्वीकर्तव्यम्। कथमेतद् भविष्यति मीमांसकमते? यतोहि लौकिकानां वाक्यानाम् आप्तश्चासौ उपदेशः इति रीत्या प्रामाण्यं, वैदिकानामपि आप्तश्चासौ उपदेशः इति रीत्या वा प्रामाण्यं स्यात्। परन्तु आप्तस्य उपदेशः इति षष्ठी तत्पुरुष समासाश्रयणेन सामान्यतः शब्दस्य प्रामाण्यं भवति। नैयायिकास्तु तयैव रीत्या सर्वेषामपि वाक्यानां प्रामाण्यं स्वीकुर्वन्ति, येषां प्रामाण्यं स्वीकर्तव्यम्। तथा च यद्यपि तत्र अप्रामाणिकानि वाक्यान्यपि भवन्ति, लौकिकानि बहूनि भवन्ति, परन्तु यत्र तावत् प्रामाणिकत्वं तत्र प्रामाणिकानां वाक्यानाम् आप्तोपदेशत्वात् आप्तस्य आप्तकर्तृकोपदेशत्वेनैव प्रामाण्यं भवति इति स्वीकार्यम्। प्रकरणपञ्चिकायां तावत् एवं प्रतिपादितमस्ति प्राभाकर मीमांसक मतानुसारेण यत् तावत् लौकिकं वाक्यं भवति तद् वाक्यं शब्द प्रमाणत्वेन न स्वीकर्तव्यम्, अपितु तत्र अनुमानात्, अर्थात् तत्र अनुमानद्वारा तद् ज्ञातं भवति। तथैव वस्तुतः वैशेषिका अपि अनुमाने एव शब्दस्य अंतर्भावं कर्तुम् इच्छन्ति, परन्तु यथा वैशेषिकमतं प्रतिपादितं भवति पूर्वपक्षरूपेण ग्रन्थेषु अनेकत्र, तया रीत्या वैशेषिकैः प्रतिपादितं स्यात् शब्दस्य अनुमाने अंतर्भावः कृतः स्यात् न वा इति सर्वं तु सन्देह विषयीभूतमेव भवति। यतोहि एषा प्रक्रिया सरला समर्था च प्रतिभाति, यया रीत्या बौद्धैः शब्दस्य अनुमानेऽन्तर्भावः कर्तुमिष्टः भवति। तथा च ते एवं वदन्ति वक्त्रभिप्रायं बोधयेयुः शब्दाः। तथा च शब्दानां किं प्रयोजनं? वक्त्रभिप्राय बोधनम्। यदि वक्त्रभिप्राय बोधनं शब्दानां प्रयोजनं तर्हि तद् अनुमानेनैव भवितुमर्हति, तत्र शब्दस्य पृथक् प्रामाण्यं न स्वीकर्तव्यम्। तथैव यथा चेष्टायाः नैयायिकाः पृथक् प्रामाण्यं न स्वीकुर्वन्ति,
पुनश्च शब्दस्य प्रामाण्य विषये यदा चर्चा क्रियते तत्र एवमपि अवगन्तव्यं भवति यत् उच्चरितवाक्येन यथा बोधः जायते तथैव लिखितवाक्येनापि बोधः जायते। तर्हि प्रक्रिया तत्र काचित् भिन्ना भिन्ना भवति, परन्तु द्वयस्यापि कृते शब्दप्रामाण्यमेव स्वीकर्तव्यं भविष्यति। तथा च एकं प्रमाणम् एकैव पद्धत्या स्वकीयम् अर्थं बोधयति। अतएव अनुमानस्य प्रामाण्यं यत् स्वीक्रियते यदि तयैव पद्धत्या शब्दोऽपि स्वकीयम् अर्थं बोधयेत् तर्हि शब्दस्य अनुमाने अन्तर्भावः समुचितः। अतएव तत्र मीमांसकाः एतत् जानन्ति सम्यक्तया। अतएव ते वेदानां प्रामाण्यम् अपौरुषेयत्वेन स्वीकुर्वन्ति। न तावत् लौकिकानां वाक्यानां कदाचिदपि अपौरुषेयत्वेन प्रामाण्यं भवितुमर्हति। तथा च अपौरुषेयाः भवन्ति वेदाः, तर्हि वेदानां प्रामाण्यम् अपौरुषेयत्वेन, परन्तु अन्येषां वाक्यानां प्रामाण्यं यद् भविष्यति तत् प्रामाण्यम् अन्यया पद्धत्या अन्यया रीत्या भविष्यति। अतएव द्वयोः कश्चन भेदः आगमिष्यति भविष्यति। तथा च अस्मिन् विषये प्राभाकरस्य अपि बौद्ध मतेन साम्यं भवति। यथा बौद्धाः वदन्ति वक्त्रभिप्रायं बोधयेयुः शब्दाः, तथैव प्राभाकरोऽपि वक्ति यत् वक्तुरभिप्रायं तु सूचयेयुः इति। शालिकनाथः तत्र प्राभाकरमतम् अनुवदति यत् वक्त्रभिप्रायं सूचयेयुः शब्दाः। तर्हि शब्दानां किं प्रयोजनं? वक्त्रभिप्राय सूचनम्। नैयायिकानां नये केवलं वक्त्रभिप्राय सूचनमेव शब्दानां प्रयोजनं न भवति, अपितु वक्त्रभिप्रायः नैयायिकानां नये शाब्दबोधं प्रति कारणं भवति। अभिप्रायो नाम इच्छा। वक्तुरिच्छा तु तात्पर्यं। नैयायिकानां नये वक्तुरिच्छाभूतायाः वक्तुरिच्छाभूतस्य तात्पर्यस्य ज्ञानमपि शाब्दबोधे कारणं भवति। अर्थात् वक्तुरिच्छा ज्ञानात् अधिकमपि किमपि शब्देन प्रमाणेन बोध्यते। अतएव शब्दस्य प्रमाणस्य पृथक् प्रामाण्यं नैयायिकाः स्वीकुर्वन्ति। तथा च केवलं तदेव न, पुनश्च एतदपि स्वीकर्तव्यं, नैयायिकानां नये प्रत्यक्षेणापि स एव अर्थः अवगन्तुं शक्यः, अनुमानेनापि शब्देनापि, परन्तु तत्र प्रक्रिया भिद्यते। तत्र एकैव पद्धतिः सर्वत्र न भवति। अनुमानस्थले तावत् व्याप्तिपुरस्सरं व्याप्तिज्ञानपुरस्सरं ज्ञानं जायते, परन्तु प्रत्यक्षे न तथा, शाब्देपि न तथा। शाब्दे यद् ज्ञानं जायते तत्र अतएव यदा प्रोक्तमस्ति न्यायसिद्धान्तमुक्तावल्यां कारिकावल्यां यदा प्रोच्यते शब्दोपमानयोर्नैव पृथक् प्रामाण्यमिष्यते अनुमानगतार्थत्वादिति वैशेषिकं मतं, तत्र द्वयोरपि खण्डनं कुर्वता विश्वनाथन्यायपञ्चाननेन एवं प्रोक्तमस्ति तन्न सम्यक् विना व्याप्ति बोधं शाब्दादि बोधतः। एतत् सम्यक् नास्ति। किं कारणं? यतो हि विना व्याप्तिबोधं शब्दबोधः जायते। अतएव शाब्दबोधस्य विना व्याप्त्यादिबोधं जायमानत्वात् शाब्दबोधस्य अनुमादिभिः पृथक्त्वं स्वीकर्तव्यम्। अनुमायां तु व्याप्तिबोधं विना कदाचिदपि ज्ञानं न भवति। शाब्दबोधे तु व्याप्तिर्नैव भासते। तत्र तु अस्माकम् अनुभव एव प्रमाणं, कुत्र व्याप्तिर्भासते कुत्र न भासते इति। तत्र प्रक्रिया भेदस्तु अस्माकं सर्वेषामपि अनुभव
तथा ही एवं भवति प्रयासः यत् शाब्दबोधे किं तद् अति अधिकं बोध्यते यत् प्रथमं नैव समागतम्। तत्र नैयायिकाः वदन्ति यत् पदानां कश्चन अर्थः भवति, अपरश्च कश्चन अर्थः भवति वाक्यस्य। पदार्थ वाक्यार्थयोः भेदः अस्ति न वा इति प्रश्नः। अस्मिन् प्रश्ने नैयायिकाः वदन्ति यत् पदार्थ वाक्यार्थयोर्भेदः भवति। पदार्थः यथा ज्ञायते न तथा वाक्यार्थः। किमन्तरं तयोः? पदार्थस्तु स्मर्यते। भवन्तः जानन्ति एव, मया पूर्वमेव प्रोक्तमासीत् यत् न्यायनयी स्मृतिः प्रमाणभूता प्रमाभूता वा न भवति। तर्हि पदार्थज्ञानं स्मृतिरूपम्, वाक्यार्थज्ञानम् अनुभवरूपम्। अनुभवरूपत्वात् तस्य प्रमात्वम्, पदार्थज्ञानस्य तु न प्रमात्वम्। तथा च नैयायिकानां नये पदवाक्ययोरपि कश्चन भेदः भवितुमर्हति, स्वीकर्तव्यः। पुनश्च पदार्थवाक्यार्थयोरपि कश्चन भेदः स्वीकर्तव्यः। पदार्थास्तु स्मृतिविषयाः भवन्ति, स्मर्यन्ते। तथैव स्मर्यन्ते यथा शक्तिज्ञानं भवति। अनन्तरं तु पदार्थेषु स्मृतेषु तेषां पदार्थानां परस्परम् अन्वययोगात् वाक्यार्थज्ञानं जायते। तर्हि सोऽयम् अन्वयांशः नवीनः विद्यते। अन्वयांशस्य नव्यतया, सर्वथा नवीनतया। पुनश्च एतदपि तत्र अवगन्तव्यं यत् केवलम् अन्वयांशः यदि ध्रियते चेत् तर्हि तस्य नवीनता न भवति। अन्वयांशस्य नवीनता तदानीमेव भवति यदा अन्वयांशः पदार्थान्तरैः सह सन्निहितो भवति, सन्नद्धः भवति, युतः भवति। यथा उदाहरणम्, एकम् उदाहरणं धृत्वा अवगन्तुं शक्यते अयम् अभिप्रायः। यथा नीलो घटः इति, तत्र नीलपदस्य अर्थः नीलः भवति, नीलरूपविशिष्टः। पुनश्च घटपदस्य अर्थः भवति घटः। तर्हि नीलो घट इति उच्यमाने नीलरूपविशिष्टस्य घटेन सह अभेदः भासते। सोऽयम् अभेदः अन्वयांशः। परन्तु अयम् अन्वयांशो अभेदः साक्षात् नैव आगन्तुम् अर्हति। तस्य भानं यदि नीलविशिष्ट घट रूपेण भवति, अर्थात नीलविशिष्ट घट अनयोः पदार्थयोर्मध्ये यदा अभेदः भासते अन्वयत्वेन, तदानीमेव तस्य अभेदता, तस्य सम्बन्धता। यथा संयोगः पृथक्त्वेन धृतः सर्वथा स्वतंत्र रूपेण धृतश्चेत् तर्हि सः गुणः इति अवगम्यते। परन्तु यदा घटपटयोर्मध्ये सः धृतः तदा सः सम्बन्धत्वेन ध्रियते। तयैव रीत्या अत्रापि अन्वयांशः यः भवति स नवीनः। अन्वयांशस्य नवीनतया समग्रोऽपि यः अंशः भवति सोऽपि नवीनः भवति। तस्य नवीनत्वात्, तदर्थबोधकत्वात् शब्दस्य प्रामाण्यं स्वीकर्तव्यं भवति। यतो हि सः नवीनः अर्थः, सर्वथापि अबोधितः अर्थः इदानीम् अवबुध्यते शब्देन प्रमाणेन। अतएव शब्दस्य प्रामाण्यं स्वीकर्तव्यम्। यत्र तावत् वैशेषिकाणां खण्डनम् आयाति तत्रापि एष एव अर्थः मनसि निधाय वैशेषिक मतलब खण्डनं विधीयते। तथा च तत्र एवं पूर्वपक्षः समुपस्थाप्यते यत् एते पदार्थाः, प्रायशः एकम् उदाहरणमेव ददामि, एते पदार्थाः मिथः संसर्गवन्तः योग्यतादिमत् पदोपस्थापितत्वात्। तत्र प्रयासः कः विद्यते यत् यः संसर्गः बोधनीयः अस्ति पूर्वम् अवबुद्धः नास्ति, स संसर्गः कथं बुध्यते।
तस्य संसर्गस्य बोधः कथं भवति, अन्वयांशस्य बोधः कथं भवति, एतदर्थं तत्र अनुमानाकारः प्रदर्श्यते। एते पदार्थाः, यतो हि पदार्थास्तु उपस्थिताः, पदार्थास्तु पदैः उपस्थिताः स्मृताः, तर्हि शब्देन किं करणीयमस्ति, शब्देन प्रमाणेन किमपि अन्यत् नैव करणीयमस्ति, अपि तु शब्देन प्रमाणेन पदार्थयोर्मध्ये सम्बन्धः बोधनीयः अस्ति। यदि ससम्बन्धः अनुमानेन बोध्यते चेत् तर्हि शब्देन यत् करणीयं तदनुमानेनैव कृतं, शब्दस्य पृथक् प्रमाणता न भवेत्। अतएव एवं प्रोच्यते यद् वैशेषिकाः अनया रीत्या संसर्गबोधं वाञ्छन्ति, यत् एते पदार्थाः मिथः संसर्गवन्तः मत्पदोपस्थापितत्वात्, यतो हि योग्यतादिमत्पदोपस्थापितः स्थापिताः एते पदार्थाः सन्ति, अतएव तेषां मध्ये कश्चन सम्बन्धः अपेक्षितः भवति। परन्तु अनेन किं कृतं, तत्र उदाहरणं दृष्टान्तः दीयते तादृश पदार्थान्तरवत्। परन्तु अत्र अनुमानस्थले योग्यतादीनामपि पृथक् कारणत्वं तु स्वीकृतं भविष्यति, यतो हि योग्यतादिमत् पदोपस्थापितत्वात् इति हेतुः प्रतिपादितः। तथा च अनुमाने तु केवलं व्याप्तिमुखेनैव कश्चन अर्थः आयाति। व्याप्तिः केवलम् अर्थस्य विषयस्य निर्धारिका भवति, अत्र तु योग्यतादिकमपि निर्धारकं भवति। परन्तु योग्यतादिकस्य हेतुत्वेन उपस्थापनं क्रियते, योग्यतायाः हेतुविधया उपस्थापनं क्रियते। पुनश्च योग्यतादिमत् पदोपस्थापितत्वे व्याप्तिर्विद्यते संबंधस्य इति मनसि निधाय एषः कश्चन पक्षः समुपस्थाप्यते। शब्दशक्ति प्रकाशिकायां जगदीश भट्टाचार्येण एतत् सर्वं सम्यक् निरूपितमस्ति। तत्र ते वदन्ति यत् कस्य हेतुत्वं स्वीकर्तव्यम्, योग्यतार्थगताकांक्षा शब्दनिष्ठानुभाविका प्रत्येकं वा मिलित्वा वा नैते लिङ्गमसिद्धितः। तत्र कारणमिदं कस्याश्चिदपि अपलापः नैव कर्तुं शक्यः, कस्याश्चिदपि परित्यागः नैव कर्तुं शक्यः। कस्याश्चिदपि नाम न वा योग्यतायाः न वा आकांक्षायाः, द्वयोरपि ग्रहणं कर्तव्यं। परन्तु तत्रैव समस्या विद्यते। योग्यतार्थगता, योग्यता तावत् अर्थगता भवति, अर्थे विद्यमाना भवति। आकांक्षा तावत् शब्दनिष्ठा सति गमिका भवति, अनुभाविका भवति, अनुभवजनिका भवति। यद्येवं तर्हि योग्यतापि स्वतन्त्रा सति अनुमापिका न भवितुमर्हति, आकांक्षापि स्वतन्त्रा सति अनुमापिका न भवितुमर्हति। पुनश्च मिलित्वापि एते द्वे अनुमापिके न भवितुमर्हतः। किं कारणं? यतोहि यदि मिलित्वा भवान् वदति चेत् तर्हि कस्य पक्षत्वं स्वीकर्तव्यं? वैशिष्ट्यम् एकत्र अपरस्य वैशिष्ट्यं कथं स्यात्? पुनश्च द्वयोः मेलनं कथं भविष्यति? मेलनं तु तदानीं स्यात् यदि द्वयोः एकत्र विद्यमानता भवेत्, परन्तु नैवमस्ति। तर्हि नैकं लिंगम असिद्धितः, असिद्धिः भवति, स्वरूपासिद्धिर्भवति। एकस्मिन् स्थले द्वयोः विद्यमानता एव नास्ति, तर्हि स्वरूपासिद्धिर्भविष्यति। पुनश्च तत्र व्याप्त्यादीनामपि असिद्धिः भविष्यत्येव, तत्सर्वमपि अवगन्तव्यम्। अत एव शब्दस्य यत् प्रामाण्यमस्ति तत् पृथक् प्रामाण्यं स्वीकर्तव्यम्, अनुमानगतार्थता शब्दस्य प्रमाणस्य न भवितुमर्हति इति जगदीश भट्टाचार्येण प्रतिपादितम्। तत्रैव एकः अपरोऽपि पक्षः प्रतिपादितः भवति। तच्च तावत् वस्तुतः शब्दस्य विषये किमपि विशिष्टम् उदाहरणं भवति। विशिष्टा काचित् स्थितिः भवति शब्दस्य। का तावत् विशिष्टा स्थितिर्भवति? यतोहि जगदीशः वदति शब्दे किमपि अपूर्वं वैशिष्ट्यमस्ति,
अतएव शब्दस्य स्वतंत्र प्रामाण्यम। किं तदपूर्वं वैशिष्ट्यम्? तत्र वदति जगदीशः, साकांक्षशब्दैर्यो बोधस्तदर्थान्वयगोचरः सोऽयं नियन्त्रितार्थत्वात् न प्रत्यक्षं न चानुमा। साकांक्ष शब्दैः यह बोधः जायते तदर्थान्वय गोचरः। साकांक्ष शब्दार्थ विषयकः यह बोधः जायते स बोधः नियन्त्रितार्थः भवति। नियन्त्रितार्थतया अयं बोधः न प्रत्यक्षं न चानुमा। तथा च इदं तावत् शब्द प्रमाणस्य किमपि अपूर्वं वैशिष्ट्यं तच्च शब्द प्रमाणस्य पृथक् प्रामाण्यं साधयति। किं तदपूर्वं वैशिष्ट्यम्? इदं हि तावदपूर्वं वैशिष्ट्यं यत् शब्दः नियन्त्रितार्थः भवति। शब्दे केवलं त एव विषयाः भासन्ते येषाम् उपस्थितिः आकांक्षा मर्यादया भवेत्, संसर्ग मर्यादया वा भवेत्, किं वा पदजन्या पदार्थोपस्थितिः भवेत्। तर्हि पदजन्या येषाम् अर्थानाम् उपस्थितिः तेषामेव भानं भवितुमर्हति शाब्दबोधे। येषां तु केनचित् अन्येन प्रकारेण उपस्थितिर्भवति तेषां तु कदाचिदपि शाब्दबोधे भानं न भवितुमर्हति। प्रत्यक्षे तु न तथा। प्रत्यक्षे तु केनचित् अन्येनापि प्रमाणेन समुपस्थितः यः अर्थः भवति स विषयः भासते कदाचित्। इदं भासते, पश्यतु। प्रत्यक्ष विषयिणी चर्चा अस्माभिः कृता अस्ति। तत्र सोऽयं देवदत्ता इति यत् ज्ञानं भवति तत्र तत्तांशः कथं भासते? तत्तांशः वस्तुतः ज्ञानलक्षण सन्निकर्ष विधया भासते। ज्ञानलक्षण सन्निकर्ष विधया तत्तांशस्य भासमानतया इदं ज्ञानं नियन्त्रितार्थिकं न भवति। यतोहि तत्र कश्चन अर्थः, अपूर्वोऽपि अर्थः यः तत्र अनुभूयते इंद्रिय संबद्धः तथा नास्ति, लौकिक संबद्धो न भवति इंद्रियेण सह। वस्तुतस्तु अलौकिक संबंधस्य तथा संबंधता भवति न वा इत्यपि विचारणीयमेव। यतोहि अलौकिकः संबन्धस्तु कश्चन तादृशः अपूर्वः कश्चन संबन्धः भवति, सन्निकर्षः भवति, यस्तु अन्यत्र न अवगन्तुं शक्यः, अनुभवितुं शक्यः। तथा च प्रत्यक्षे तावत् तस्यापि विषयस्य भानं भवति। यह विषयः सर्वथा अपूर्वः भवति, प्रकारान्तरेण उपस्थितः भवति। तथैव अनुमानेपि कस्यचन तादृशस्यापि अर्थस्य बोधो भवति यह अर्थः प्रकारान्तरेण उपस्थितः। यथा पर्वतः वह्निमान् धूमादित्यत्र यदनुमानं भवति अनुमितिर्जायते पर्वतः वह्निमान् इत्याकारिका अनुमितिः। तत्र पर्वते वह्नि संबन्धः अनुमित्या ज्ञायते। पर्वतस्तु प्रत्यक्षतः एव उपलब्धः, प्रत्यक्षेणैव प्रमाणेन उपलब्धः विद्यते पर्वतः। वह्निश्च स्मृतः विद्यते, परन्तु शाब्दबोधे किं भवति? अनया रीत्या कश्चन अपूर्वः अंशः नैव भासते। स एव अंशः भासते, स एव पदार्थः भासते यस्तावत् पदजन्यः स्यात्, पदजन्य पदार्थोपस्थिति विषयो भवेत्, किं वा संसर्ग मर्यादा भाष्यो भवेत्। अन्यस्तु कश्चन तथा अर्थः नास्ति यह शाब्दबोधे भासेत। अतएव शाब्दबोधस्य किमपि अपूर्वं वैशिष्ट्यं भवति नियन्त्रितार्थकत्वम्। तथा च नियन्त्रितार्थकतया शब्दस्य प्रमाणस्य पृथक् प्रामाण्यं स्वीकर्तव्यम्। अयं तावत्
एतादृशो विशेषः भवति, यह विशेषः कुत्रचित् नास्ति, न वा प्रत्यक्षे, न वा अनुमितौ, न वा उपमितौ। अतएव शब्दस्य पृथक् प्रामाण्यं स्वीकर्तव्यम्। ये तावत् बौद्धाः वा चार्वाकाः वा शब्दस्य प्रामाण्यं स्वीकर्तुं नोद्यताः, तेषां तु अयम् अभिप्रायः भवति यत् वस्तुतः नार्थं शब्दाः स्पृशन्ति हि, शब्दाः अर्थं न स्पृशन्ति। यदि तावत् शब्दाः अर्थं न स्पृशन्ति तर्हि शब्दस्य विषयः कः? तर्हि विषय एव नास्ति वस्तुतः, अतएव शब्दस्य प्रामाण्यं न स्वीकर्तव्यम्। बौद्धास्तावदेवमेव ते वदन्ति यत् शब्दस्य कश्चन विषयः तथा नास्ति, यः बोधनीयो भवेत्। यस्तु बोध्यते स तु बाह्यः नास्ति, कदाचिदपि बाह्यः न भवितुमर्हति। अतएव शब्दस्य प्रमाणता न स्वीकर्तुं शक्यते। तथा यत्र कथंचित् तत्र अनुमानेऽन्तर्भावः इत्यपि सर्वत्र स्पष्टतया न प्रोच्यते, केवलम् इदमेव प्रोच्यते यथा प्रोक्तमस्ति विकल्पयोनयः शब्दा विकल्पा शब्दयोनयः। तर्हि विकल्पस्तावत् शब्द प्रयोगं प्रति कारणं भवति, पुनश्च शब्दोपि विकल्पं जनयति। अतएव विकल्प जनकत्वात् शब्दस्य कुतः प्रामाण्यं स्यात्? तर्हि विकल्पस्य यः विषयः स विषयस्तु नास्त्येव, स तु अर्थो न भवति। यतोहि तेन विकल्प विषयीभूतेन काचिदपि अर्थक्रिया न संपादयितुं शक्या। तर्हि अर्थः स एव येन काचित् अर्थक्रिया संपादनीया भवेत्। नैयायिकास्तु एवं वदन्ति यत् वस्तुतः सामान्य विशेष रूपेण अर्थद्वयं भवति। सामान्यं विशेषः, विशेषो नाम व्यक्तिः, सामान्यं तत्र भासते, तत्र विद्यते अवच्छेदकतया कथंचित् विशेषणतया। तर्हि सामान्य विशिष्टा व्यक्तिः प्रत्यक्षस्यापि विषयो भवति, अनुमानस्यापि विषयो भवति। सैव व्यक्तिः शब्दस्यापि विषयः भवति। अतएव प्रत्यक्षस्य, अनुमानस्य, उपमा शब्दस्य त्रयाणामपि तयैव रीत्या प्रामाण्यं स्वीकर्तव्यम्। इति प्रत्यक्षस्य इति शब्दस्य प्रमाणस्य स्वीकृतिरावश्यकी इति तावत् नैयायिकानां मतं, नैयायिकानां सिद्धान्तः भवति। तथा च शब्दस्य, शब्दप्रमाणस्य तथा स्वरूपं स्वीकर्तव्यं। यत्र यद्यपि इदमपि तत्र अवगन्तव्यं यत् यथा मीमांसकाः बौद्धाश्च ज्ञानस्य प्रामाण्यार्थं तस्य अनधिगत विषयत्वम् अपेक्षन्ते, न तथा नैयायिकाः। अनधिगत विषयत्वाभावेपि प्रमाणस्य प्रामाण्यं स्वीकर्तव्यम् इति नैयायिकानां पक्षः। कुतः? तत्र आधारभूतम् इदं भवति, कारणं यत् प्रमायाः स्वरूपं किमस्ति? प्रमायाः स्वरूपमस्ति तदवति तत्प्रकारक अनुभवत्वम्। तर्हि यदि तदवति तत्प्रकारक अनुभवत्वम् अस्ति चेत् तर्हि प्रामाण्यं स्वीकर्तव्यं। तेन काचित् क्षतिर्न भवति, तस्य स्वरूपस्य काचित् क्षतिर्न भवति यदि अनधिगत विषयत्वं नास्ति चेत्। अतएव धारावाहिकानामपि ज्ञानानां घटो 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 अनया रीत्या जायमानानां ज्ञानानामपि प्रामाण्यं नैयायिकाः स्वीकुर्वन्ति। यतोहि तत्र तदवति तत्प्रकारकत्वं विद्यते। अतएव शब्दप्रमाणस्यापि यदि कदाचित् अनधिगत विषयत्वं न भवति, यद्यपि तथा अनधिगत विषयत्वं शब्दप्रमाणस्य नास्ति इत्यपि न, अधिगत विषयत्वं, यतोहि अधिगत विषयत्वं कं पुरुषमादाय प्रोच्यते। यः जनः बोधनीयः अस्ति,
एकः वक्ता भवति, अपरस्तु श्रोता। वक्ता वक्तृदृष्ट्या अनधिगत विषयत्वं प्रोच्यते चेत् तर्हि तत्र काचिदेतादृशी आपत्तिः संघटते। परन्तु वक्तारं मनसि निधाय न तथा प्रश्नः समुपस्थाप्यते। यतोहि आप्तोपदेशस्य प्रामाण्यं स्वीक्रियते, आप्तोपदेशस्य शब्द प्रमाणता स्वीक्रियते, तर्हि आप्तोपदेशस्तु वक्तारम् उद्दिश्य न भवति, उपदेशस्तु श्रोतारम् उद्दिश्य भवति। तर्हि श्रोतो कृते यद्वाक्यम् आगतं वक्तृसकाशात् तस्य वाक्यस्य अनधिगत विषयत्वमेव विद्यते। अज्ञातार्थ ज्ञापकत्वं भवति, तर्हि अज्ञातार्थ ज्ञापकत्वं भवति, तर्हि तस्य प्रामाण्यम्। पुनश्च यदि मा भूत् नाम कि कश्चन अर्थः अस्माभिः ज्ञातोऽपि तदानीमपि तस्य वाक्यस्य प्रामाण्यं कुतो न स्वीकरणीयम्। यथा पुरो विद्यमाना गौर्व्यक्तिः यदि चक्षुषा प्रत्यक्षीकृता, तदनन्तरं तत्र कश्चित् एवं वदति अयं गौरिति, तर्हि तस्य वाक्यस्य कुतो न प्रामाण्यं स्यात्। यतोहि तस्य वाक्यस्यापि प्रामाण्यं स्वीकर्तव्यमेव। यतोहि तेन वाक्येन किं ज्ञानं जन्यते? इदं विशेष्यक गोत्र प्रकारकं ज्ञानं जन्यते। इदं भवति, इदं पदेन उद्दिश्यमाना व्यक्तिस्तत्र विशेष्यतया भासते। तत्र विशेष्यभूतायां व्यक्तौ इदं पदेन बोध्यायां गोत्वं प्रकारीभूय भासते। तर्हि तदवति तत्प्रकारकत्वम् अस्ति। यतोहि इदं प्रत्ययेन इदं पदेन बोध्यमाना या व्यक्तिः तत्र गोत्वं विद्यते। तर्हि यत्र गोत्वं विद्यते तत्रैव यदि गोत्वं प्रकारीकृत्य ज्ञानं जायते, तर्हि तस्य ज्ञानस्य प्रामाण्यं कुतो न स्वीकर्तव्यम्। अवश्यमेव तस्य ज्ञानस्य प्रामाण्यं भवेत्। अत एव नैयायिकाः एवं वदन्ति यत् ज्ञान प्रामाण्यं वस्तुतः अधिगत अनधिगत निरपेक्षं भवति। अधिगत विषयमपि चेत् तर्हि तस्य प्रामाण्यं भवितुमर्हति। तत्र तु एवं प्रश्नः कदाचित् उत्थापयितुं शक्यते यत् यदि एवमस्ति चेत् तर्हि स्मृतेः प्रामाण्यं कुतो न नैयायिकाः स्वीकुर्वन्ति। स्मृतेरपि प्रामाण्यं स्वीकर्तव्यं। यतोहि तत्तु येषां मते स्मृतेः येषां मते प्रमाणस्य अनधिगत विषयत्वम् आवश्यकं, तन्मते स्मृतेः प्रामाण्यं मा भूत्। परन्तु नैयायिकानां नये ये तावत् नैयायिकाः अनधिगत विषयत्वं प्रमाणस्य स्वरूपे नान्तर्भावयन्ति, तेषां मते स्मृतेः प्रामाण्यं कुतो न भवेत्। तत्र एवं प्रोच्यते वस्तुतः स्मृते प्रामाण्यं नास्ति, अत्र कारणम् अन्यत्। यतोहि स्मृतिः ज्ञानकाले यथा बोधयति तत्र तदवति तत्प्रकारकत्वं न भवति। तदवति तत्प्रकारकत्वं तथा न भवति। अतएव तस्य यतोहि तत्र उच्यते स्मृतेः याथार्थ्यमेव कुतः, यथार्थता तत्र नास्ति। यतोहि यस्मिन् काले यत्र यद् भासते तस्मिन् काले तत्र तद् यदि अस्ति तदानीमेव तस्य प्रामाण्यं स्यात्। परन्तु पश्यतु, यदि कश्चन जनः ह्यः घटं दृष्टवान् कुत्रचित् स्थले, अद्य इदानीं घटं स्मरति, तर्हि यदि ह्यः तत् स्मरति, ह्यः का ह्यस्तनीयस्य घटस्य स्मरणं भवति, तर्हि तत्र इदानीं तस्य तत्र प्रामाण्यं किमपि आवश्यकं न भवति। अद्य यदि ज्ञानं भवति तर्हि अद्यतनं यज्ञानं यदि तज्ज्ञानं तस्य घटस्य विद्यमानतां तत्र बोधयति, तत्र घटस्तु इदानीं नास्ति, कदाचित् एवं भवितुमर्हति सः घटः विनष्टः,
अस्तु नाम यदि न विनष्टश्चेत् तर्हि तस्य घटस्य तत्र विद्यमानता कदाचित् घुणाक्षरन्यायेन काकतालीयन्यायेन वा भवेत्, परन्तु नैवं रीत्या तस्य प्रामाण्यं स्वीकर्तव्यम्। अतएव स्मृते पुनश्च वस्तुतः स्मृते कुतो न प्रामाण्यम् अस्मिन् विषये एवं वदन्ति नैयायिकाः यत् तान्त्रिकाणां स्मृति व्यतिरिक्ते एव ज्ञाने प्रामाण्य व्यवहारः प्रमात्व व्यवहारः, अतएव स्मृतेः प्रामाण्यं न स्वीक्रियते। पुनश्च तस्य उपयोगोऽपि कश्चन नास्ति, इदमपि कारणम्। अन्यथा तु तदवति तत्प्रकारकत्वं यदस्ति तद् यदि विद्यते तत्र तर्हि प्रामाण्य स्वीकारेपि काचित् क्षतिर्नास्ति, परन्तु स्मृतेः प्रामाण्यं न स्वीक्रियते नैयायिकैः। परन्तु शब्दस्य विषये तादृशी स्थितिर्नास्ति। शब्दः यः अस्ति स शब्दः वस्तुतः सर्वथापि नवीनम् अर्थं बोधयति, यतोहि तस्य यद् यः सम्बन्धांशः भवति स सम्बन्धांशः सर्वथापि नवीनोंशः, पूर्वम् अबोधितः अंशः, अतएव तस्य अर्थस्य बोधकत्वात् शब्दस्य प्रामाण्यं स्वीकर्तव्यम्। पुनश्च आप्तोपदेश इति रीत्या यदि शब्दस्य प्रामाण्यं स्वीक्रियते तर्हि नैयायिकानां नये आप्तता तु सर्वेषां, ऋष्यार्य म्लेच्छानां समानोऽयम् आप्तपदप्रयोगः, अर्थात यह कश्चिदपि अतएव उपमान प्रमाण विषये तत्र अतिदेशवाक्यं यद्भवति आरण्यकस्य पुरुषस्य वाक्यं तद्भवति। अतएव आरण्यकस्य पुरुषस्य इदं वाक्यम् अस्ति तर्हि तत् प्रमाणं नास्ति इति न स्वीकर्तव्यम्। अपितु आरण्यक पुरुषस्य इदं वाक्यमस्ति तदानीमपि तस्य प्रामाण्यं स्वीकर्तव्यं, तत्र काचित् समस्या नास्ति। यतोहि आरण्यकः तत्र आरण्यक वस्तूनि पदार्थांच सम्यक्तया जानाति, सम्यक्तया परिचिनोति। अतएव गवय विषये तस्य यत् कथनं भवति तत् कथनं सर्वथैव स्वीकारार्हं भवति, स्वीकरणीयं भवति। अतएव तत्र अतिदेशवाक्यजन्यं यत् ज्ञानं तदाधारीकृत्य उपमान प्रमाणस्य प्रवृत्तिर्जायते। तथा च सर्वेषामपि येषां तावत् यथार्थता भवति, ज्ञानं यथार्थं विद्यते, यथार्थ ज्ञानं वान् यः अस्ति आप्तः तस्य यज्ञानमस्ति तस्य ज्ञानस्य प्रामाण्यं स्वीकर्तव्यम्। परन्तु तत्र अनुमानेन यत्र आप्तत्व सिद्धिर्भवतु नाम अनुमानेन, परन्तु यत् प्रामाण्यं भवति तत् प्रामाण्यं तत्र भिन्नं भवति। अतएव वस्तुतः ज्ञानान् कस्यचिदपि प्रमाणस्य यत् प्रामाण्यं भवति तत् प्रामाण्यं भवति अर्थपरिच्छेदकत्वात् प्रामाण्यम्। अतएव यदि कुत्रचित् किमपि प्रमाणं किंचित् अन्यत् प्रमाणम् उपकरोति तदानीमपि तस्य प्रमाणस्य प्रामाण्यं भवत्येव। यतोहि अर्थपरिच्छेदने तस्य स्वतः एव स्वतन्त्रं प्रामाण्यं भवति, तत्र केनचित् अन्येन प्रमाणेन किमपि न क्रियते। तथा च अनया दिशा शब्द प्रमाणस्य यत् स्वरूपम् अस्ति, वस्तुतः शब्द प्रमाणस्य इदमेव स्वरूपं यत् आप्तोपदेशः। पुनश्च शब्द प्रमाणं द्विविधं भवति नैयायिकानां नये, एकं तु दृष्टार्थकं भवति, अपरं तु अदृष्टार्थकं भवति। दृष्टार्थकम् अदृष्टार्थकं च। तथा च यत् अदृष्टार्थकं भवति शब्द प्रमाणं तत्र अस्मदादिदृष्ट्या कदाचिदपि तत्र अनुभवः तथा न भवितुमर्हति, अर्थात ज्ञातार्थ ज्ञापकता न भवितुमर्हति। अर्थात सर्वथापि तत्र अनधिगत विषयत्वमेव भविष्यति। यद्यपि तत्रापि एवं प्रष्टुं शक्यते यत् यथा योगिनः भवन्ति,
योगिनां यज्ञानं जायते यतो हि योगिनोऽपि ये सर्वमपि ज्ञातुं प्रभवन्ति। तर्हि योगिनः यदि सर्वमपि ज्ञातुं प्रभवन्ति तर्हि भूत भविष्यत् वर्तमान काल स्थितानां सर्वेषामपि पदार्थानां तेषां ज्ञानं जायते। अतएव कर्मणां यत् फलमस्ति यथा अदृष्टार्थकं नाम इत्यस्य अर्थः भवति यस्य अर्थः अदृष्टः विद्यते, अर्थात यस्य अर्थः दृष्टो न भवति। यथा एवमुच्यते विश्वजिता यजेत स्वर्गकामः, स्वर्गं यः कामयते, स्वर्गः यस्य कामना विशिष्टः कामना विषयः भवति सः विश्वजित यागं कुर्वीत। तर्हि विश्वजिता यजेत स्वर्गकामः इत्यत्र विश्वजित यागस्य फलत्वेन स्वर्गस्य परिगणनं क्रियते, परन्तु अयम् अर्थस्तु न अस्माभिः द्रष्टुं शक्यते, न वयं तथा समर्थाः स्मः। यतो हि स्वर्गस्तु मरणानन्तरमेव लभ्यते, न ततः प्राक्। अतएव अदृष्टार्थकं शब्द प्रमाणमस्ति। यत्र एवं प्रोच्यते येन अनेन कर्म अनेन कृतेन इदं लब्धं भवति, अनेन कृतेन इदं लब्धं भवति, अर्थात यत्र संध्या वंदनादीनां यज्ञयागादीनां पुनश्च कलंज भक्षणादीनां यत्तावत् विधानं भवति, यत्तावत् निषेधः भवति, तेषां फलम् अस्माभिः नैव अनुभवितुं शक्यते, न द्रष्टुं शक्यते। अतएव तत्प्रमाणं भवति अदृष्टार्थकम्। अतएव तस्मिन् विषये प्रश्नः भवति दृष्टार्थकस्य शब्दस्य प्रामाण्यं भवतु नाम। अतएव तत्र पश्यतु न्यायसूत्रकृता एवं प्रोक्तमस्ति मंत्रायुर्वेद प्रामाण्यवच्च तत्प्रामाण्यम्। वेदस्य कुतः प्रामाण्यं? यथा आयुर्वेदस्य प्रामाण्यं भवति, मंत्रस्य यथा प्रामाण्यं भवति, यथा इष्ट साधकानां मंत्राणां यथा प्रामाण्यं सिद्धं भवति, यथा च आयुर्वेदस्य प्रामाण्यं सिद्धं भवति। यतो हि तत्र किं भवति, आयुर्वेदे यद्विधीयते यत् एवं आचरणे कृते सति दुःख निवृत्तिः रोग निवृत्तिर्भवति, अस्य पदार्थस्य सेवने कृते सति रोग निवृत्तिर्भवति, हरितकी भक्षणे कृते सति दोषः शाम्यति। तथैव एतत् सर्वं यत् अनुभूयते तत् कथम् अनुभूयते? अतः यद्यपि तथा अनुभूयते अतएव तद् बोधकस्य वाक्यस्य प्रामाण्यं स्वीक्रियते। तथा च मंत्रायुर्वेद प्रामाण्यवत् तत्प्रामाण्यम् इति यदा प्रोक्तमस्ति तर्हि एवं केषाञ्चन प्रामाण्यं स्वीकृतं प्रामाण्यं भवति, तथैव अन्येषामपि प्रामाण्यं भविष्यति। अन्येषामपि वाक्यानां प्रामाण्यं भविष्यति। तथा च किं जातं, दृष्टभागस्य प्रामाण्यं सिद्धं तेनैव अदृष्टभागस्यापि अदृष्टार्थकस्यापि प्रामाण्यं सिद्धं भवति इति नैयायिकानां पक्षः भवति शब्दप्रमाणविषये। तर्हि शब्दस्तावत् आप्तोपदेशः, पुनश्च शब्दस्य इदं किञ्चित् वैलक्षण्यं भवति, सर्वथा वैलक्षण्यं भवति, यत् कुत्रचित् अन्यत्र प्रमाणे नास्ति, प्रत्यक्षेपि नास्ति, अनुमानेपि नास्ति, उपमानेपि नास्ति। तथा यतो हि यथा उपमानस्य निरूपणं कृतमस्ति, कदाचित् एवं कश्चन स्वीकुर्यात् एवं अवगच्छेत् यत् उपमान प्रमाणस्य विषयोपि अत्यन्तं सीमितः विद्यते, तस्य प्रक्रियापि सीमिता भवति, परन्तु तत्र कश्चन अंशः मया न प्रोक्तः आसीत् तस्मिन् दिने, सः अंशोऽपि यदि विचार्यते चेत्, यतो हि तत्र केवलं साधर्म्य ज्ञानेनैव उपमितिर्भवति इति न, अपितु वैधर्म्य ज्ञानेनापि उपमितिर्भवति, असाधारण धर्म ज्ञानेनापि उपमितिर्भवति। तर्हि तत्र तथा नियन्त्रितार्थकत्वं नास्ति।
पुनश्च तत्र किमपि अपरं वैलक्षण्यं भवति उपमाने, तर्हि शब्द प्रमाणे इदं तावद् वैलक्षण्यं यत् शब्द प्रमाणं नियन्त्रितार्थकं भवति, केवलं तस्यैव अर्थस्य बोधं कारयति, तस्यैव तमेव विषयं बोधयति। यः विषयः सर्वथापि अन्येन प्रमाणेन अन्येन प्रकारेण स्मारितो न भवेत्। अतएव तावत् घटपदेन घटस्य स्मरणं भवति, तस्य शाब्दबोधः भवति, परन्तु हस्तिनमानय इति कथनेन द्वयं लभ्यते। पश्यतु, हस्तिनमानय इति कथनेन द्वयं लभ्यते। हस्तिनः आनयनं यदा क्रियते तदा कश्चन जनः हस्तिनं कथम् आनयिष्यति? तर्हि हस्तिनः आनयन काले हस्तिपकस्यापि आनयनं करणीयं भवति, परन्तु हस्तिपकस्यापि आनयनं यत् करणीयं भवति, आनयनं करोति स जनः, तर्हि पश्यतु कस्मिन् अर्थे शब्दस्य प्रामाण्यं? हस्तिनः आनयन विषये शब्दस्य प्रामाण्यं, हस्तिपकस्य आनयन विषये शब्दस्य प्रामाण्यं न भवति तत्र। यतोहि तत्र सः अर्थः शब्देन नैव बोधितः, अपितु स अर्थः प्रमाणान्तरेण बोधितः। अतएव नैयायिकानां नये पदानां केवलं द्विविधैव शक्तिः स्वीक्रियते। एका अभिधारूपा शक्तिः, अपरा च एका अभिधारूपा शक्तिः, अपरा च लक्षणारूपा शक्तिः। शक्त्या बोधा जायते, लक्षणारूपया शक्त्या भी बोधा जायते, अन्या काचित् शक्तिर्नैव स्वीक्रियते तथा नैयायिकैः। तेषां बोधः भवति, यदि बोधः भवति तत्र इदं तावद् अवगन्तव्यं, बोधः अपि भवेत् तदानीमपि शब्दबोधरूपता नास्ति। शाब्दबोधरूपता तु तेषामेव अर्थानां तस्यैव तेषामेव भवति ये तावत् अनेन क्रमेण शक्त्या वा उपस्थिताः सन्ति, पुनश्च तत्रापि एका प्रक्रिया भवति, यस्याः प्रक्रियायाः विषये अग्रे बोधयिष्यामि अग्रिमे व्याख्याने। यत्र बोधः भवति स एव अर्थः अवगन्तव्यः भवति, स एव अर्थः शब्द प्रमाणेन बोधनीयः भवति। नैयायिकाः व्यञ्जनायाः शक्तित्वं न स्वीकुर्वन्ति। काचित् शक्तिर्नास्ति नैयायिकानां नये। प्रश्नः भवितुमर्हति, यदि व्यञ्जनाशक्तिर्नास्ति चेत् कथं बोधः जायते? तत्र एकम् उदाहरणं द्रष्टुं शक्यते। गच्छ गच्छसि चेत् कान्त पन्थानः सन्तु ते शिवाः, तत्रैव भूयाद् यत्र गतो भवान्। हे कान्त, यदि भवान् गच्छति चेत् तर्हि गच्छतु भवान्। एत्कान्त पन्थानः सन्तु ते शिवाः, ते पन्थानः शिवाः सन्तु। अथ च ममापि जन्म तत्रैव भूयाद् यत्र गतो भवान्, यत्र भवान् गतः ममापि जन्म भूयात्। एवं कथनेन किं भवति, किं लभ्यते? तत्र व्यञ्जनवादिनः एवं यदि कथनं भवति, तेन कथनेन इदं लभ्यते यत् पुनर्जन्म तदानीमेव भवितुमर्हति यदा कश्चन मृतः। अमृते पुनर्जन्म न भवितुमर्हति। तर्हि अनेन इदं लब्धं भवति, यत् इदं ज्ञातं भवति यत् त्वयि गते अहं जीविता न भविष्यामि, अहं मरिष्यामि इति। तर्हि इदं ज्ञानं यद् भवति तज्ज्ञानं व्यञ्जनाबलात् जायते। किं नैयायिकाः एतादृशं ज्ञानं नैव स्वीकरिष्यन्ति? तत्र नैयायिकाः एवं वदन्ति, तत्र एतादृश ज्ञानस्वीकारे काचित् समस्या नास्ति। एतादृशं ज्ञानं तु जायते तत्र, परन्तु अयं मानसः बोधः भवति। मानसो बोधः नाम शब्दजन्यो बोधो न भवति। अतएव सर्वोऽपि लोकः व्यञ्जनालभ्यम् अर्थं नैव जानाति।
केवलं तादृशाः एव जनाः सहृदयाः बुद्धिमन्तः प्रज्ञाशालिनः व्यञ्जनालभ्यम् अर्थम् अवगच्छन्ति। अयं तु प्रवाद एव वस्तुतः विद्यते यद् व्यञ्जनापि काचन शक्तिः, काचन पदानां वृत्तिः। तर्हि वृत्तिद्वयमेव विद्यते, केवलम् अभिधा लक्षणा च, अभिधया लक्षणया च अर्थः उपस्थितो भवति, स्मृतो भवति। तर्हि स्मृतो भवति तदनन्तरं बोधः जायते। तर्हि पश्यतु, प्रथमं शक्त्या अर्थः उपस्थितो भवति, तदनन्तरं तेषाम् अर्थानां संयोजनक्रमेण शाब्दबोधः जायते, अन्वयबोधो जायते। परन्तु किं व्यङ्ग्यार्थोऽपि तथा उपस्थितः भवति? नैव भवति इत्यत्र तु अस्माकम् अनुभव एव शरणम्। व्यङ्ग्यार्थस्तु प्रथमम् अभिधेयार्थस्य लक्ष्यार्थस्य वा बोधे संजाते व्यञ्जनालभ्यः अर्थः बोधितः भवति। अतएव व्यङ्ग्यार्थः व्यञ्जना कदाचिदपि शब्दस्य वृत्तिर्न भवति। अस्तु नाम अद्य शब्दस्य प्रामाण्यविषये, तस्य स्वरूपविषये किमपि मया प्रतिपादितम्। अग्रिमेषु व्याख्यानेषु अन्यत् प्रतिपाद्यते। अद्य अत्रैव विरमामि। धन्यवादाः।